य अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते सम्भवा नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्री न्यायांशवे नमा नमोहितकृते नित्यं धर्माय तपनाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणि नमस्ते सप्तसप्तये एकस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्वभू सुताय च भीमजाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्यायानिश एतन्यादिक्यनाम

सरस्वती आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवादराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवा नमो गोपतयो दिशा च पतये नम नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमो हितकृते नित्यं धर्माय तपनाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै नमस्तुभ्यं एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व स्तारासुताय च भीमजाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्यायानिषत् एतन्यादि

सूर्याय नित्याय रवये कार्यभानवे भास्कराय मतङ्गाय मार्ताण्डाय विवस्वते, आदित्याय आदिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय ग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते सम्भवा नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्रे र्माय तपनाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपौत्राय नमो निश एतन्यादित्यना कामे व सुव्रता सर्वकामे वसुव्रता सर्वकामेव सुव्रता नमः सूर्या मार्ताण्डाय विवस्वते आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवामि नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्रे य तपनाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्वभू नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपौत्राय नमो लक्ष्यायानिश एतञ्ज्ञाधिक्यना

अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते सम्भवा नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्रे न्यायांशवे नमा नमोहितकृते नित्यं धर्माय तपनाय च हरये हरितास्वाय विश्वस्य पतये नमा विष्णवे ब्रह्मणि नमस्ते सप्तसप्तैः एकस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्याय निश एतन्यादित्यना

मार्ताण्डाय विवस्वते आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवा नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्रे विधात्रे च आर्ये वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमोहितकृते नित्यम् धर्माय तपनाय च हरये हरिताश्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै हि नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्वभू य च भीमजाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो निश एतन्यादित्यना सर्वकामेव सुव्रता सर्वका